येषु प्रियेषु तामसु कामः तामसु कामः कामो धामसु धामसु कामो भूतस्य भूतस्य कामो धामसु धामसु कामो भूतस्य धामस्विति धामसु कामो भूतस्य भूतस्य कामः कामो भूतस्य भव्यस्य भव्यस्य भूतस्य कामः कामो भूतस्य भव्यस्य भूतस्य भव्यस्य भव्यस्य भूतस्य भूतस्य भव्यस्य भव्यस्येति भव्यस्य सम्रालेक एकत् सम्राट् सम्रालेको विव्येकत् सम्राट् सम्रालेको वि सम्राडिति सम्राट् एको विव्येक एको विराजति राजव्येक एको विराजति विराजति राजति विराजति राज